एकादशः सर्गः। अगस्त्याश्रमः। अग्रतः प्रययौ रामः सीता मध्ये सुमध्यमा पृष्ठतस्तु धनुष्पाणिर्लक्ष्मणो अनुजगामः तौ पश्यमानो विविधान् शैलप्रस्थान् वनानि च नदीश्च विविधारम्या जग्मतुः सीतया सह सारसांश्चक्रवाकांश्च नदीपुलिनचारिणः सरांसि च सपद्मानि युक्तानि जलजैः यूतबद्धांश्च पृषतान् मदोन्मत्तान् विषाणिनः महिषांश्च वराहांश्च नागांश्च द्रुमवैरिणः ते गत्वा दूरमध्वानं लम्बमाने दिवाकरे ददृशुस्सहितारम्यं तटाकं योजनायतं पद्मपुष्करसम्बाधं गजयूथैरलङ्कृतं सारसैर्हंसकादम्बैः सङ्कुलं जलचारिभिः प्रसन्नसलिले रम्ये तस्मिन् सरसि शुश्रुवे गीतवादित्यनिर्घोषो न तु कश्चन दृश्यते ततः कौतूहलाद्रामो लक्ष्मणश्च महाबलः मुनिं धर्मभृतं नाम प्रट्टं समुपचक्रमे इदमत्यद्भुतं श्रुत्वा सर्वेषान्न महामुने कौतूहलं महज्जातं किमिदं साधु कथ्यतां वक्तव्यं यदि चेद्विप्र नातिगुह्यमपि प्रभो तेनैव मुक्तो धर्मात्मा राघवेण मुनिस्तदा प्रभावं सरसकृत्स्नमाख्यातमुपचक्रमे इदं पञ्चाप्सरो नाम तटाकं सार्वकालिकं निर्मितं तपसा राममुनिना माण्डकर्णिना सहितेऽपि तपस्तीव्रं माण्डकर्णिमहामुनिः दशवर्षसहस्राणि वायुभक्षो जलाश्रयः ततः प्रव्यथिताः सर्वे देवाः साग्निपुरोगमाः अब्रुवन्वचनं सर्वे परस्परसमागताः अस्माकं कस्यचित्स्थानमेष प्रार्थयते मुनिः इति संविघ्नमनसः सर्वे ते त्रिदिवौकसः तत्र कर्तुं तपोविघ्नं देवैः सर्वैर्नियोजिताः प्रधानाप्सरसः पञ्च विद्युच्छलितवर्चसः अप्सरोभिस्ततस्ताभिर्मुनिर्दृष्टपरावरः नीतो मदनवश्यत्वं सुराणां कार्यसिद्धये ताश्चैवाप्सरसः पञ्च मुनेः पत्नीत्वमागताः तटाके निर्मितं तासामस्मिन् अन्तर्हितं गृहं तथैवाप्सरसः पञ्च निवसन्त्यो यथा सुखं रमयन्ति तपोयोगान् मुनिं यौवनमास्थितं तासां संक्रीडमानानामेष वादित्रनिस्वनः श्रूयते भूषणोन्मिश्रो गीतशब्दो मनोहरः आश्चर्यमिति तस्यैतद् वचनं भावितात्मनः राघवः प्रतिजग्राह सह भ्रात्रा महायशाः एवं कथयमानस्य ददर्शाश्रममण्डलं कुशचीरपरिक्षिप्तं ब्राह्म्या समावृतं प्रविश्य सह वैदेह्या लक्ष्मणेन च राघवः उवाच मुनिभिः सर्वैः पूज्यमानो महायशाः तथा तस्मिन् स्तकाकुत्स्थः श्रीमत्याश्रममण्डले उषित्वा तु सुखं तत्र पूज्यमानो महर्षिभिः जगाम चाश्रमांस्तेषां पर्यायेण तपस्विनां तेषामुषितवान् पूर्वं सकाशे स महास्त्रवित् क्वचित् परिदशान्मासानेकं संवत्सरं क्वचिच्च चतुरो मासान् पञ्चषट्चापरान् क्वचित् अपस्त्राधिकं मासादप्यर्धमधिकं क्वचित् त्रीन्मासानष्टमासांश्च राघवो न्यवसत्सुखम् एवं संवसतस्तस्य मुनीनामाश्रमेषु वै रमतश्चानुकूल्येन ययुः संवत्सरादश परिवृत्य च धर्मज्ञो राघवः सह सीतया सुतीक्ष्णस्याश्रमं श्रीमान् पुनरेवाजगामः स तमाश्रममासाद्य मुनिभिः प्रतिपूजितः तत्रापि नवसद्रामः किञ्चित्कालमरिन्दमः अथाश्रमस्थो विनयात् कदाचित्तं महामुनिम् उपासीनः सकाकुत्स्थः सुतीक्ष्णमिदमब्रवीत् अस्मिन्नरण्ये भागवन्नगस्त्यो मुनिसत्तमः वसतीति मया नित्यं कथा कथयतां श्रुतं न तु जानामि तन्देशं मनस्यास्य महत्तया कुत्राश्रममिदं पुण्यं महर्षेस्तस्य धीमतः प्रसादात् तत्र भवतः सानुजः सह सीतया आगस्त्यमभिगच्छेयमभिवादयितुं मुनिं मनोरथो महानेषा हृदि मे परिवर्तते यदहन्तं मुनिवरं शुश्रूषेयमपि स्वयम् इति रामस्य स मुनिः श्रुत्वा धर्मात्मनो वचः सुतीक्ष्णः प्रत्युवाचेदं प्रीतो दशरथात्मजम् अहमप्येतदेव त्वां वक्तुकामः स लक्ष्मणम् अगस्त्यमभिगच्छेति सीतया सह राघव दिष्ट्या त्विदानीमर्थेऽस्मिन् स्वयमेव ब्रवीषि माम्
अहमाख्यामि ते वत्स यत्रागस्त्यो महामुनिः योजनान्याश्रमादस्माद्याहि चत्वारि वै ततः दक्षिणेन महान् श्रीमानगस्त्यभ्रातुराश्रमः स्थलीप्राये वनोद्देशे पिप्पलीवनशोभिते बहुपुष्पफले रम्ये नानाशकुनिनादिते पद्मिन्यो विदितास्तत्र प्रसन्नसलिलाः शिवाः हंसकारण्डवाकीर्णाश्चक्रवाकोपशोभिताः तत्रैकां व्युष्य प्रभाते रामगम्यतां दक्षिणां दिशमास्थाय वनषण्डस्य पार्श्वतः तत्रागस्त्याश्रमपदं गत्वा योजनमन्तरं रमणीये वनोद्देशे बहुपादसंवृते रंस्यते तत्र वैदेही लक्ष्मणश्च सह त्वया स हि रम्यवनोद्देशो बहुपादपसङ्कुलः यदि बुद्धिः कुता द्रष्टुमगस्त्यन्तं महामुनिम् अद्यैव गमने बुद्धिं रोचयस्व महायशः इति रामो मुनेः श्रुत्वा सह भ्रात्राभिवाद्य च प्रतस्थेऽगस्त्यमुद्दिश्य सानुजः सीतया सह पश्यन् वनानि रम्याणि पर्वतांश्चाभ्रसन्निभान् सरांसि सरितश्चैव पथि मार्गवशानुगाः सुतीक्ष्णेनोपदिष्टेन गत्वा तेन पथा सुखम् इदं परमसंहृष्टो वाक्यं लक्ष्मणमब्रवीत् एतदेवाश्रमपदं नूनं तस्य महात्मनः अगस्त्यस्य मुनेर्भ्रातरुदृश्यते पुण्यकर्मणः यथा हिमे वनस्यास्य ज्ञाताः पथिसहस्रशः सन्नतापलभारेण पुष्पभारेण च द्रुमाः पिप्पलीनां च पक्वानां वनादस्मादुपागतः गन्धोऽयं पवनोत्क्षिप्तः सहसा कटुकोदयः तत्र तत्र च दृश्यन्ते संक्षिप्ताः काष्ठसञ्चयाः लूनाश्च पथि दृश्यन्ते दर्भा वैडूर्यवर्चसः एतच्च वनमध्यस्थं कृष्णाभ्रशिखरोपमं पावकस्याश्रमस्थस्य धूमाग्रं सम्प्रदृश्यते विविक्तेषु च तीर्थेषु कृत्स्नानाद्जातयः पुष्पोपहारं कुर्वन्ति कुसुमैः स्वयमार्जितैः तत्सु तीक्ष्णस्य वचनं यथा सौम्यमया श्रुतम् आगस्त्यस्याश्रमो भ्रातुर्नूनमेष भविष्यति निगृह्य तरसा मृत्युं लोकानां हितकाम्यया यस्य भ्रात्रा कृते यन्दिक् शरण्या पुण्यकर्मणा इहैकदा किल शूरो वातापिरपि चोल्पलः भ्रातरौ सहितावास्तां ब्राह्मणघ्नो महासुरो धारयन् ब्राह्मणं रूपमिल्वलः संस्कृतं वदन् आमन्त्रयति विप्रान् स्म श्राद्धमुद्दिश्य निर्घृणः भ्रातरं संस्कृतं कृत्वा ततस्तं मेषरूपिणं तान् द्विजान् भोजयामास श्राद्धदृष्टेन कर्मणा ततो भुक्तवतां तेषां विप्राणामिल्वलोऽब्रवीत् वातापे निष्क्रमस्वेति स्वरेण महतावदन् ततो भ्रातुर्वचः श्रुत्वा वातापिर्मेषवन्दनन् भित्त्वा भित्त्वा शरीराणि ब्राह्मणानां विनिष्पतत् ब्राह्मणानां सहस्राणि तैरेवं कामरूपिभिः विनाशितानि संहृत्य नित्यशः पीशिताशनैः अगस्त्येन तदा देवैः प्रार्थितेन महर्षिणा अनुभूय किल श्राद्धे भक्षितस्य महासुरः ततः सम्पन्नमित्युक्त्वा दत्त्वा हस्तोदकं ततः भ्रातरं निष्क्रमस्वेति चेल्वलः सोऽभ्यभाषत सतं तथा भाषमाणं भ्रातरं विप्रघातिनम् अब्रवीत् प्रहसन् धीमानगस्त्यो मुनिसत्तमः कुतो निष्क्रमितुं शक्तिर्मया जीर्णस्य रक्षसः भ्रातुस्ते मेषु रूपस्य गतस्य यमसाधनम् अथ तस्य वचः श्रुत्वा भ्रातुर्निधनसंशयं प्रदर्शयितुमारेभे मुनिः क्रोधान्निशाचरः सोऽभिद्रवन्मुनिश्रेष्ठं मुनिना दीप्ततेजसा चक्षुषा नलकल्पेन निर्दग्धा निधनं गतः तस्यायमाश्रमो भ्रातुः तटाकवनशोभितः विप्रानुकम्पया येन कर्मेदं दुष्करं कृतम् एवं कथयमानस्य तस्य सौमित्रिणा सह रामस्यास्तङ्गतः सूर्यः सन्ध्याकालोऽभ्यवर्तत उपास्य पश्चिमां सन्ध्यां सह भ्रात्रा यथाविधि प्रविवेशाश्रमपदं तमर्षिं सोऽभ्यवादयत् सम्यक् प्रतिगृहीतश्च मुनिना तेन राघवः न्यवसत्तान्निशामेकां प्राश्य मूलफलानि च तस्यां रात्र्यामतीतायां विमले सूर्यमण्डले भ्रातरं तमगस्तस्य ह्यामन्त्रयत राघवः अभिवादये त्वां भगवन् सुखमध्युषितां निशाम् आमन्त्रये त्वां गच्छामि गुरुन्ते द्रष्टुमग्रजं
गम्यतामति तेनोक्तो जगाम रघुनन्दन यथोदिष्टेन मार्गेण वनं तच्छावलोकयन् नीवारान् पनसां तालान् निशितान् वञ्जुलान्धवान् चीरबिल्वान् मधुकांश्च बिल्वान् अपि च तिन्दुकान् पुष्पितान् पुष्पिताग्राभिर्लताभिरनुवेष्टितान् ददर्श रामः शाताशास्तत्र कान्तारपादपान् हस्तिहस्तैर्विमृदितान् वानरैरुपशोभितान् पृष्ठतोऽनुगतं वीरं लक्ष्मणं लक्ष्मीवर्धनं स्निग्धपत्रा यथा वृक्षा यथा शान्तमृगद्विजाः आश्रमो नातिदूरस्थो महर्षेर्भावितात्मनः अगस्त्य इति विख्यातो लोके स्वेनैव कर्मणा आश्रमो दृश्यते तस्य परिश्रान्तश्रमापहः प्राज्यधूमाकुलवनः चीरमालापरिष्कृतः प्रशान्तमृगयूथश्च नानाशकुनिनादितः निगृह्य तरसा मृत्युं लोकानां हितकाम्यया दक्षिणाधिकृता येन शरण्या पुण्यकर्मणा तस्येदमाश्रमपदं प्रभावाद्यस्य राक्षसैः दिगियन् दक्षिणात्रासादृश्यते नोपभुज्यते यदा प्रभृति चाक्रान्ता दिगियं पुण्यकर्मणा तदा प्रभृति निर्वैराः प्रशान्ताः प्रशिताशनाः नाम्ना चेयं भगवतो दक्षिणा दिक्प्रदक्षिणा प्रथितादृशु लोकेषु दुर्धर्षा क्रूरकर्मभिः गतिर्निरोद्धोन्निरतो भास्करस्याचलोत्तमः निदेशं पालयन्यस्य विन्ध्यः शैलो न वर्धते अयं दीर्घायुषस्तस्य लोके विशुतकर्मणः आगस्त्यस्याश्रमः श्रीमान् विनीतजनसेवितः एष लोकाचितः साधुः हिते नित्यरतः सताम् अस्मादभिगतानेष श्रेयसा योजयिष्यति आराधयिष्याम्यत्राहं अगस्त्यन्तं महामुनिं शेषं च वनवासस्य सौम्यवत्स्याम्यहं प्रभो अत्र देवाश्च गन्धर्वाः सिद्धाश्च परमश्रयः अगस्त्यन्नियताहारं सततं पर्युपासते नात्र जीवेन्मृषावादी क्रूरो वा यदि वा शठः नृशंसः कामवृत्तो वा मुनिरेष तथाविधः अत्र देवाश्च यक्षाश्च नागाश्च पतगैः सह वसन्ति नियताहारा धर्ममाराधयिष्णवः अत्र सिद्धा महात्मानो विमानैः सूर्यसन्निभैः त्यक्तदेहा नवैर्देहैश्वर्याताः परमर्षयः यक्षत्वममरत्वं च राज्यानि विविधानि च अत्र देवाः प्रयच्छन्ति भूतैराराधिताः शुभैः आगताः स्माश्रमपदं सौमित्रे प्रविशाग्रतः निवेदयेह मां प्राप्तमृषये सीतया सह इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अरण्यकाण्डे अगस्त्याश्रमो नाम 11 सर्गः। जानकीकान्तस्मरणं जय जय राम राम।